दामोदराष्टकम् नमामीश्वरम् सच्चिदानन्दरूपम् लसत्कुण्डलम् गोकुले भ्राजमानम् यशोदाभयोलूखलाधावमानम् परामृष्ठमत्यन्ततो धृत्य गोप्य रुदन्तम् मुहुर्नेत्रयुग्मम् रुजन्तम् कराम्भोजयुग्मेन सातङ्कनेत्रम् मुहुष्वासकम् पत्रिरेकाङ्ककण्ठस्थितग्रैव दामोदरम् भक्तिबद्धम् इति धृक्स्वलीलाभिरानन्दकुण्डे स्वघोषम् निमज्जन्तमाख्यापयन्तम् तदीयोषिताज्ञेषु भक्तैर्जितत्वम् पुनः प्रेमतस्थम् शतावृत्तिवन्दे वरं देवमोक्षम् न मोक्षावधिं वा न मोक्षा चान्यम् वृणेऽहं वरेशादपिह इदम् ते गोपालबालं सदा मे मनस्याविरास्ताम् किमन्ये इदं ते मुकाम्भोजमत्यन्तनीलैर्वुतं कुन्तलैस्निग्धरक्तैश्च गोप्य मुहुश्चुम्बितम् बिम्बरक्तधरं मे मनस्याविरास्ताम् अलं लक्षलाभै नमो देवदामोदरानन्तविष्णो प्रभो दुःखजालाब्धिमग्नम् कृपादृष्टिवृष्ट्यातिदीनं बतानु गृहाणे माम् अग्न्यमेद्यक्षिदृश्यः कुबेरात्मजौ बद्धमूर्त्यैव यद्वत् त्वया मोचितौ भक्तिभाजौ कृतौ च तथा प्रेमभक्तिं स्वकं मे प्रयच्छ न मोक्षे ग्रहो मेऽस्ति दामोदरेह नमस्तेऽस्तु धाम्ने त्वदीयो त्वदीयोधरायाथ विश्वस्य धाम्ने नमो राधिकायै त्वदीयप्रियायै नमो नं लीलाय देवाय तुभ्यम् इति श्री दामोदराष्टकं सम्पूर्णम् श्रीनारायणस्तोत्रम् नारायण नारायण जय हरे नारायण नारायण जय गोपालहरे करुणापारा वारा वरुणालय गम्भीरा नारायण नवनीरदसङ्काशा कृतकलिकल्मशनाशन नारायण यमुनातीरविहार धृतकौस्तुभमणिहार नारायण पीताम्बरपरिधान सुरकल्याणनिधान नारायण मञ्जुलगुञ्जाभूष मायामानुषवेश नारायण राधाधर मधुरसिक रजनीकरकुलतिलक नारायण मुरलीगानविनोद वेदस्तुतभूपाद नारायण वारिजभूषाभरण राजीवरुक्मिणी रमण नारायण जलरुहदलनिभनेत्र जगदारम्भकसूत्र नारायण पातकरजनीसंहार करुणालय मामुद्धर नारायण अभवकक्षयकंसारे क्षयकंसारे केशवकृष्णमुरारे नारायण हाटकनिभ पीताम्बर अभयं कुरु मे मावर नारायण दशरथराजकुमार दानवमदसंहार नारायण गोवर्धनगिरिरमणा गोपीमानसहरण नारायण सरयूतीरविहार सज्जनऋषिमन्दारा नारायण विश्वामित्रमकर्त्रा विविधपरा सुचरित्रा नारायण ध्वजवज्राङ्कुशपादा भरणीसुतसह मोद नारायण जनकसुता प्रतिपाला जय जय संस्कृतिलीला नारायण दशरथ वाग्धृतिबारा दण्डकवनसञ्चार नारायण मुष्टिकचाणूरसंहारा मुनिमानसविहार नारायण वालिनिग्रहशौर्या वरसुग्रीवहितार्या नारायण माम्मुरलीकरधीवर पालय पालय श्रीधर नारायण जलनिधिबन्धन धीरा रावणकण्ठविधार नारायण ताटकमर्दन राम नटगुणविविध दडाड्या नारायण गौतमपत्नीपूजन करुणाघनावलोकन नारायण सम्भ्रमसीताहार साकेतपुरविहार नारायण अचलोद्धृतिचञ्चत्करभक्तानुग्रहतत्पर नारायण नैगमगान गमगानविनोद नारायण इति श्रीमच्छङ्कराचार्यविरचितनारायणस्तोत्रम्